इदं विष्णुर्विचक्रमे त्रेधा निददे पदं समूढमस्य वागुं सुरे ओमस्य श्री उत्तरचरित्रस्य रुद्र ऋषिः महासरस्वती देवता अनुष्टुप्छन्दः धीमाशक्तिः भ्रामरी बीजं सूर्यस्तत्त्वं सामवेदस्वरूपं श्रीमहासरस्वती प्रीत्यर्थे उत्तरचरित्रपाठे विनियोगः ध्यानं घण्टाशूलहलानि शङ्खमुसले चक्रं धनुष्यायकम् हस्ताब्धे दशतीं खडान्तविलसच्छीतां सुतुल्यप्रभा गौरी देहसमद्भवान्तर्गतामाधारभूतां महापूर्वामग्रसरस्वतीमनुमते तुम्भादिदैत्यार्दिनीं वां नमश्चन्द्रियायै ॐ लीलीं शिरोराज पुराशुम्भणशुम्भाभ्यामसुराभ्यां सचीपतेः त्रैलोक्यमीनभागाश्च कृतामदबलाश्रयात् तावेव सूर्यदां तत्त्वधिकारं तथैन्दवम् कौबेरमथयाम्यन्तचक्राते वरुणस्य च तावेव पवनर्थं च चक्रतुर्बन्धकर्म च ततो देवा विदग्धौतां कृष्णराज्याः पराजिताः निराधिकारास्त्रिदशास्ताभ्यां सर्वे निराकृताः महासुराभ्यां तां देवीं संस्मरन् पराजिताः तयास्माकं वरो दत्तो यथा वत्सस्मृताः भवतां नाशयिष्यामि तत्क्षणात् परमापदः इति कृत्वा मतं देवा हिमवन्तं नकेश्वरम् यद्वस्तत्र ततो देवीं विष्णुमायां मृदुष्टवः देवावोचः नमो देव्यै महादेव्यै शिवायै सततं नमः नमः प्रकृते भद्रायै नियताः प्रणतास्पदा रौद्रायै नमो नित्यायै गौर्यै धात्र्यै नमो नमः ज्योत्स्नायै चेन्द्ररूपिण्यै सुखायै सततं नमः कल्याण्ये प्रणतामृत्यै सिद्धे कूर्मे नमो नमः नैऋत्ये भूभृता लक्ष्मी सर्वाण्यै ते नमो नमः दुर्गायै दुर्गपारायै धारायै सर्वकारिण्यै ख्यात्यै तथैव कृष्णायै धूम्रायै सततं नमः अतिसौम्यातिरौद्रायै नकास्तस्यै नमो नमः नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः या देवी सर्वभूतेषु विष्णुमायेति शब्दिदा नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु चेदनेत्यवदीयते नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु बुद्धिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु निद्रारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षुधारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु छायारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शक्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तृष्णारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु क्षान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु जातिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लज्जारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु शान्तारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु कान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु लक्ष्मीरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु वृत्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु प्रतिरूपेण संस्थिता
नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु दयारूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु तुष्टिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु मातृरूपेण संस्थिता नमस्तस्यै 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 नमो नमः या देवी सर्वभूतेषु भ्रान्तिरूपेण संस्थिता नमस्तस्यै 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 नमो नमः इन्द्रियाणामधिष्ठात्री भूतानां चाखिलेषु या भूतेषु तदन्तस्यै व्याप्त्यै देव्यै नमो नमः चितिरूपेण या कृत्स्नमेतद्व्याप्य स्थिता जगदे नमस्तस्यै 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 नमो नमः सुरासुरैः पूर्वमभेदसंश्रयात् सुरेन्द्रेण दिनेषु सेविता भद्रान् चापदः यासां प्रथम सोऽर्थगरीपिताभिधैरस्माभिरीजातसुरैर्नमस्यते या च स्मृता दक्षिणमेव हन्ति नः सर्वापदो भक्तिविनम्रमूर्तिभिः ऋषिरुवाच एवं स्तवाभियुक्तानां देवानां तत्र पार्वती स्नातुमभ्याययोतो ये जाह्नव्यानृपनन्दना सा प्रवीतान् सुरान् सुप्रोद्भवद्भिः स्तूयते त्रगा शरीरकोशतस्तास्या समुद्भूता प्रवीक्षिवा स्तोत्रम् ममेतत्क्रियते सम्भते इत्यजनाकृतैः देवैः समेतैः समरेण शुम्भेन पराजितैः शरीरकोशाद्यत्रस्याः पार्वत्या निःसृताम्बिका कौशिकेन समस्तेन ततो लोकेषु गीयते तस्यां यदनिगतायां च कृष्णा भूत्साविपार्वती कालिकेतुसमाख्याता हिमाचलकृताश्रया ततोऽम्बिकाम्बरं रूपं बिभ्राणां सुमनोहरम् ददर्शचण्डोमण्डश्च भृत्यो शुम्भनिशुम्भयोः ताभ्यां शुम्भाय चाख्याता सा देव सुमनोहरा काव्यास्ते श्रीमहाराजभासयन्ती हिमाचलम् नैव तादृक्वचद्रूपं दृष्टं येन तदुत्तमम् न्यायदां काव्यसौ देवी कृतां चासुरेश्वर स्त्रीरत्नमतिचार्वाण्ये द्योतयन्ते दिशस्थिरा साधुतिष्ठदेव्येन्द्रदां भवान् द्रष्टुमर्हति यानि रत्नानि मनयो गजाश्वादीन वै प्रभो त्रैलोक्येतु नमस्तानि साम्प्रतं भ्रान्तिते गृहे ऐरावतः समानीतो गजरत्नं पुरन्दरात् पारिजातदलश्चायादैवोच्चैश्रवाहयः विमानं हंससंयुक्तमेतत्तिष्ठतिरेऽङ्गणे रत्नभूतमिहानीतं निरासेद्वेतसोद्धृतम् निधिरेण महापद्मः समानीतो धनेश्वरात् किञ्जल्किनीं ददोताद्धर्मालामम्लानमङ्गजा छत्रं देवारुणं देहे काञ्चनस्रावितिष्ठति तथायं स्यन्दनिवरो यः पुरासीत् प्रजापतेः मृत्योरुत्क्रान्तिका नाम शक्तिरीशत्वया हृता वाहस्सलिलराजस्य भ्रातुस्तवपरिग्रहे विजृम्भस्सार्थिजातास्तमस्तारत्नजातयः वह्निरपि ततो तभ्योमग्धशौचेतवाससि एवं दैत्येन्द्ररत्नानगमस्तान्याहृतानि ते स्त्रीरत्नमेषा कल्याणी त्वयाकस्मान्न गृह्यते ऋषिरुवाच निशम्येति वचः शुम्भः सतता चण्डमुण्डयोः प्रेषयामास सुग्रीवं दूतं देव्या महासुरम् इति चेतिरवक्रव्यासा वचनान् मम यथा चाप्येति सम्प्रेत्या तथा कार्यं त्वया लघु स तत्र गत्वा यत्रास्ते शैलोद्देशेति शोभने तानि देवीं ततः प्राहस्लक्ष्मं मधुरया गिरा दूतोवाच दैवेत्येषः शुम्भस्त्रैलोक्ये परमेश्वरः दूतोऽहं प्रेषदस्तेन त्वत्सकाशमिहागतः अव्याहताज्ञः सर्वासु यशदा देवयोनिषो निर्जिताकलदयित्याः सगदाः शरणुष्वदते मम त्रैलोक्यमखिलं मम देवावसानुगाः यज्ञभागानहं सर्वानुपाश्नामि पृथक् पृथक् त्रैलोक्यरत्नानि मम वश्यान्यशेषतः
तथैव गजरत्नं च हृत्वा देवेन्द्रवाहनम् क्षीरोदमठोदमश्वरत्नं ममाहरेः उच्चैश्रवसंज्ञं तत्प्रणिपत्यसमर्पितम् यानि चान्यानि देवेषु गन्धर्वेषु रकेषु च रत्नभूतानि भूतानि तानि मय्येव शोभने श्रीरत्नभूतां त्वां देवि लोके मन्यामहे वयम् सातमस्मानुभागस्य यतो रत्नभुजो वयम् मां वा ममानुजं वा विनिशुम्भमुरुविक्रमम् भजत्वं चञ्चलाभागिरत्नवैयादिवैयतः परमेश्वर्यमदलं प्राप्स्यते मत्परिग्रहात् एतद्विद्ध्यात्मालोच्य मत्परिग्रहतां व्रज ऋषिरुवाच इत्युक्ता सा तदा देवी गम्भीरान्तस्मिता जगौ दुर्गा भगवती भद्रायैनं धार्यते गजगदे देव्युवाच सत्यमुक्तं त्वया नात्र मिथ्या किञ्चित् प्रयोजितम् त्रैलोक्याधिपते शुम्भो निशुम्भश्चापि तादृशः किं तत्र यत्प्रतिज्ञायं मिथ्या तत्क्रियते कथम् श्रूयतामल्पबुद्धित्वा प्रतिज्ञाया कृता पुरा यो मां जयति सङ्ग्रामे यो मे दर्पं व्यपोहति यो मे प्रतिमलो लोके समे भर्ता भविष्यति तदा गच्छतु शम्भोऽत्र शम्भो वा महाबलः मां चिप्त्वा किं चिरेणात्र पाणिं गृह्णात मे लघो दोवाच अवलिप्तासि मैवं त्वं देवि ब्रूहि ममाग्रहः त्रैलोक्येकः पवादिते शुम्भनिशुम्भयोः अन्येषामपि दैत्यानां सर्वे देवायुवैकुधी तिष्ठन्ति सम्मुखे देवी पुनश्री त्वमेकिका इन्द्राद्याः सकला देवाः सर्वेषां न संयुगे शुम्भादीनां कथं तेषां श्रीप्रयास्यसि सम्मुखम् सा त्वं गच्छ मयैवोक्ता पार्श्वं शुम्भनिशुम्भयोः तेषाकर्षणनिर्घोता गौरवागमिष्यसि देव्युवाच एवमेतत्बली शुम्भो निशुम्भश्चादिवीर्यवान् किं करोमि प्रतिज्ञा मे यदनालोचिता पुरा सत्वं गच्छ मयोक्तं ते तदेतत्सर्वमादृतः तदा चक्ष्वायुरेन्द्राय सयुक्तं करोतु तत् कदम्बार्पणमस्तु ध्यानम् नागाधीश्वरविठ्ठलां फणिफणोक्तं सौररत्नावली भास्वद्देहलतां दिवाकरनिभां नेत्रत्रयोद्भासिताम् मालाकुम्भकपालनीलजकरां चन्द्रार्धचूडाम्बरां सर्वज्ञेश्वरभैरवाङ्गनिलयां पद्मावतीं चिन्तये ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच इत्याकर्णवजो देव्या सदूतोऽमर्षपूरितः समागम्य दैत्यराजाय विस्तरात् तस्य दूतस्य तद्वाक्यमाकर्ण्यासुरराट्टतः सक्रोधः प्राह दैत्यानामधिपं धूम्रलोचनम् ये धूम्रलोचनाशुत्वं ससैन्यपरिवारितः कामानयपदात् दुष्टां केशाकर्षणविह्वलाम् तत्परित्राणकचित् वोत्तिष्ठते परः सहन्तव्यो मरो वापि यक्षो गन्धर्व एव वा ऋषिरुवाच तेनाज्ञप्तः शीघ्रं सदेत्यो धूम्रलोचनः व्रतः शक्या सहस्राणामसुराणां द्रुतं ययो सदृष्टादां ददो देवी विहिनाचलसंस्थिताम् जगादोच्चे प्रयायीर्मूलं शुम्भयोः न चेत् प्रीत्या भवति मद्भर्तारमुपैष्यति तदा बलान्नयाम्येष केशाकर्षणविह्वला देव्युवाच दैत्येश्वरेण प्रहितो बलवान् बलसंवृतः बलान्नकसिमेवं तमेवन्दे करोम्यहम् ऋषिरुवाच इत्युक्तः सोऽपि तावत्तामसुरो धूम्रलोचनः हुङ्कारेणैव भस्मसाचकाराम्बिका ततः अधकृद्धं महासैन्यमसुराणां तथाम्बिका अवशदायकैस्तीक्ष्णैरसा शक्तिपरस्पतैः ततोऽधुतटः कोपा कृत्वा नागं सुभैरवम्
प्रपादासुरसेनायां सिंहो देव्याः स्ववाहनः कांश्चित्करप्रहारेण दैत्यानास्येन चापरान् आक्रम्यन्राजामरेणान्यान् जघानसमहासुरान् केषाञ्चित् पाटयामास नखैः कोष्ठानि केसरी तथा दलप्रहारेण शिरांसि कृतवान् पृथगे यच्छन्नबाहुशरदकृतास्तेन तथा परे अवोचरतिरम् कोष्ठादन्येषान् धृतकेसरः क्षणेन तद्बलम् सर्वम् क्षयम् नीतम् महात्मना तेन केसरिणा देव्या वाहनेनातिकोपिना श्रुत्वा तमसुरम् देव्या निहतम् धूम्रलोचनम् बलम् चक्षयतम् कृत्स्नम् देवी केसरिणा ततः शुभोपदेत्यादिपतिशम्भः प्रस्फुरिताधरः आज्ञापयामास चलो चण्डमुण्डो महासुरौ हे चण्ड हे मुण्डबलैर्बहुभिः परिवारितौ तत्र गच्छन गत्वा समानीयताम् लघु केशेष्वागृह्यपत्वा वा युधिवः संशयो युधे तदा शेषायुधे सर्वैरसुरैर्विहन्यताम् तस्याम् महदायाम् दुष्टायाम् सिंहे च विनिपातिते शीघ्रमागम्यताम् बद्ध्वा गृहीत्वा तामथाम्बिकाम् श्रीजगदम्बार्पणमस्तु ध्यानम् ध्यायेयम् रत्नपीठे सुरकरपटितम् शृण्वतीम् श्यामलाङ्गीम् न्यस्तेकाङ्ग्रीम् सरोजे शशिशकलधराम् वल्लकीम् वादयन्तीम् कल्हारबद्धमालाम् नियमितविलसच्चोलिकाम् रक्तवस्त्राम् मातङ्गीम् शङ्खपात्राम् मधुरमधुमताम् चित्रकोद्भासिभालाम् ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच आज्ञप्यास्ते ततो दैत्याश्चण्डमुण्डपुरोगमाः चतुरङ्गबलोपेता विदुरक्षुद्यतायुधाः अदृशस्ते ततो देवी भीषद्भासाम् व्यवस्थिता सिंहस्योपरि शैलेन्द्रशृङ्गे महति काञ्चने ते दृष्ट्वा ताम् समादोतमुद्यमम् चक्रुरुद्यताः आकृष्टदामसिधरास्तथान्येतत्समीपगाः ततः कोपम् दकारोच्चैरम्बिका दानरीन् प्रति कोपेन चास्यावदलम् मशीवर्णमभूत्पदा मृगुलीकुलिलात्तस्य ललाटबलगाधृतम् कालीकरालवदना विनिष्क्रान्तादिवासिनी विचित्रगड्वाङ्गराणिरमालाविभूषणा दीपिधर्मपरीघाना शुष्कमांसादिभैरवा अतिभिस्तारवदना जिह्वाललनभीषणा निमग्ना रत्ननयना नादा भूरिददिङ्मुखा सा वेगेनापि पतिता घातयन्ती महासुरान् सैन्ये तत्र सुरारीणामभक्षयतद्बलम् आर्णिग्राहाग्राहि योधकण्ठासमन्वितान् समादायैकहस्तेन मुखे जिक्षेप वानरान् तदेव योधम् सुरगे रथम् सारथिनाथः निक्षिप्य वक्त्रे दशने सर्वयम् यदि भैरवम् एकम् जग्राह केशेषु ग्रीवायामदचापरम् पादेनाक्रम्य चैवान्यमुरसान्यमपोधयते तैर्मुक्तानि सहस्राणि महास्त्राणि तथासुरैः मुखेन जग्राहर्षा दशनैर्मदितान्यपि बलिना तत्फलम् सर्वमसुराणाम् दुरात्मनाम् अमर्दाभक्षयच्चान्यानन्याश्चादयत्तदा असिनानि यदा केचित् खड्वाङ्गताडिताः जग्मरुर्विनाशमसुरादन्ताग्राभिगतास्तथा क्षणेन तद्बलम् सर्वमसुराणाम् निवादितम् दृष्ट्वा चण्डोऽभिद्रावताम् कालीमतिभीषणा सरवर्षैर्महाभीमैर्भीमाक्षीम् ताम् महासुरः छादयामास चक्रे च मुण्डः क्षिप्ते सहस्रशः तानि चक्राण्यनेकानि विषमानानि तन्मुखम् बभुर्यथार्कबिम्बानि सुबहोनि घनोदरम् ततो जहासातिरुषा भीमम् भैरवनादिनी
काली करालवदना दुर्दर्शनशनोज्ज्वला उत्थाय च महासिंहम् देवी चण्डमधावत गृहीत्वा चास्य केशेषु शिरस्तेनासिनाच्छिनते अधमण्डोऽप्यधावत्तादृष्ट्वा चण्डनिपातितम् तमप्यपातयद्धूतो सा खड्गाभिहतम् वृषा अधशेषम् ततः सैन्यम् दृष्ट्वा चण्डम् निपातितम् मुण्डम् च महावीर्यम् दिशो भेदे भयातुरम् शिरश्चण्डस्य काली च गृहीत्वा मुण्डमेव च प्राह प्रचण्डाट्टहासमिश्रमभ्येत्य चण्डिका मया तवात्रोपहृतो चण्डमुण्डो महावशो युद्धयज्ञे सुतम् शुम्भम् निशुम्भम् च हनिष्यसि ऋषिरुवाच तावानीतो ततो दृष्ट्वा चण्डमुण्डो महासुरौ उवाच कालीम् कल्याणी ललितम् चण्डिका वचः यस्माच्चण्डम् च मुण्डम् च गृहीत्वा त्वमुपागता चामुण्डेति तथा लोके ख्याता देवी भविष्यसि जगदम्बार्पणमस्तु ॐ ध्यानम् अरुणाम् करुणादरङ्गिताक्षेन्द्रभासाङ्कुशबाणचापहस्ताम् अणिमादिभिरावृता मयूखैरहमित्येव भावये भवानी ॐ नमश्चण्डिकायै ॐ ऋषिरुवाच चण्डे जनिहरे दैत्ये मुण्डे जमिनिपातिते बहुलेषु दैन्येषु क्षितेष्वसुरेश्वरः शुभप्रभाभवान् उद्योगम् सर्वसैन्यानाम् दैत्यानामादिदेशः अद्य सर्ववदैर्दैत्या षडशीतिरुदायुधाः कम्बूरान्तुरशीतिर्निर्यान्तुः सबलैर्वृताः कोटिवीर्याणि 50 कुलानि वै शतम् कुलानि धूम्राणाम् निर्गच्छन्तु ममाज्ञया कालकादौ हृता मौर्याः कालिकेयास्तथासुराः युद्धाय सज्जा निर्यान्तु आज्ञया त्वरिता मम इत्याज्ञाप्यासुरपतिः शुम्भो भैरवशासनः गर्जगाम महासैन्यसहस्रैर्भवभिर्वृतः आयान्तम् चण्डिका दृष्ट्वा तत्सैन्यमतिभीषणम् जास्मनैः पूरयामास धरणीकगणान्तरम् ततस्य महामहानादमतीव कृतवान् नृपा घण्टास्वनेन दानादानम्बिकाचोपरिमहयते धनज्या सिंहघण्टानाम् नादापूरितनिर्मुखा निनादैर्भीषणे काले दिग्गे विस्तारितारिणा तम् निनादमपश्रुत्य दैत्यसैन्ये चतुर्दिशम् देवी सिंहस्तथा काली सरोधैः परिवारिताः एतस्मिन्नन्तरे भूपविनाशाय सदृशा भवायामरसिंहानामतिवीर्यबलान्विताः ब्रह्मेश गुहविष्णूनाम् तथेन्द्रस्य सदक्रयः शरीरेभ्यो विनिष्क्रम्य तद्रूपैश्चण्डिकान्ययुः यस्य देवस्य यद्रूपम् यथा भूषणवाहनम् तद्वदेव तच्छक्तुरसुराण्योद्धमाययो हंसयुक्तविमानाग्रे साक्षसूत्रकमण्डलुः आयाता ब्रह्मणः शक्तिर्ब्रह्माणी साभिधीयते माहेश्वरी वृषारूढा त्रिशूलवरधारिणी महाहिमलया प्राप्ता चन्द्ररेखा विभूषणा कौमारी शक्तिहस्ता च मयूरवरवाहना योद्धमभ्याययो दैत्यानम्बिका गुहरूपिणी तथैव वैष्णवी शक्तिर्गरुडोपरि संस्थिता शङ्खचक्रगदाशार्ङ्गखड्गहस्ताभ्युपाययौ यज्ञवाराहमधुलम् रूपं या बिभ्रतो हरेः शक्तिः साप्याययो तत्र वाराहीम् बिभ्रतीतनो नारसिंहेर्नृसिंहस्य बिभ्रति सदृशम् वपुः प्राप्ता तत्र क्षेमक्षिप्रनक्षत्रसंहतिः वज्रहस्ता तथा वैन्द्री गजराजोपरि स्थिता प्राप्ता सहस्रनयना यथा शक्रस्तथैव सा
ततः परिवृतस्ताभिरीशानो देवशक्तिभिः हन्यन्दामसुरा शीघ्रं मम प्रीत्याह चण्डिका ततो देवी शरीरात्तु विनिष्क्रान्तादिभीषणा चण्डिका शक्तिरत्युग्रा शिवा शतनिनादिनी सा धूम्रजटिलमीशानमपराजिता दोदत्तं गच्छ भगवन् पार्श्वं शुम्भं शुम्भयोः ब्रूहि शुम्भं निशुम्भं च दानवावति गर्वितो एतान्ये दानवास्तत्र युद्धाय समुपस्थिताः त्रैलोक्यमिन्द्रो लभतां देवाः सन्तो हविर्भुजः यूयं प्रयातपादायां जीवतिमिच्छतः बलाबले पादशेद्धवन्तो युद्धकाङ्क्षिणः तदा गच्छदृप्यन्तमच्छिवाप्यजिते नमः यतो नियुक्तो दैत्येन दया देव्या शिवः स्वयम् शिवदूते लोकेऽस्मिन् तथा साख्यातिमागता देवी श्रुत्वा वचो देव्या सर्वाख्यातमहासुराः अमर्षापूरिता जग्मर्यत्र कात्यायनी स्थिता ततः प्रथममेवाग्रे शरशक्तिश्च वर्षरध्वकामर्षास्तां देवी ममरारयः सा च तान् प्रहितान् बाणान् शूलशक्तिमनस्वधान् चिच्छेदलीलयात्मादधनुर्मुक्तैर्महेषुभिः शस्याघ्रास्तथा काली शूलपानविदारितान् खड्वाङ्गवोचितांश्चारीन् कुर्वती वितरत्तदा कमण्डलजलाक्षेपहतवीर्यान् हतोजसः ब्रह्माणि चाकरोच्छत्रूणेन स्मधावति माहेश्वरी त्रिशूलेन धाचक्रेण वैष्णवी दैत्यान्दघानकौमारी तथा शक्त्यादिकोमना ऐन्द्री कुलिशपातेन शतशो दैत्यदानवाः वेदुर्विदारिणां प्रत्यामृतिरौघप्रवर्षिणः तुण्डप्रहारविध्वस्तादंष्ट्राग्रक्षणवक्षसः वाराहमूर्त्यान्यमलं शक्रेण च विदारिताः नखैर्विदारितांश्चान्यान् भक्षयन्ति महासुरान् सारसिंहे च चाराजो नागापूर्णदिगम्बरा चण्डाट्टहासेरसुराः शिवज्योत्यभिदूषिताः वेदः पृथिव्याम् पतितांस्तांश्चकाराससाददा इति मातृगणम् क्रुद्धम् मर्दयन्तम् महासुरान् दृष्ट्वाभ्युपायैर्विविधैर्नेषुर्देवादिसैनिकाः पलायनपरान् दृष्ट्वा दैत्यान् मातृगणार्दितान् योद्धमभ्याययो क्रुद्धो रक्तबीजो महासुरः रक्तबिन्दुर्यदा भूमो पतत्यस्य शरीरतः समुत्पतति मेदिन्यां सत्रमाणो महासुरः ईदेशगधापाणिरिन्द्रशक्त्या महासुरः तदक्षैन्द्रे स्वभद्रेण रक्तबीजमताडयते कुलेशेनाहतस्याशु बहुजुस्रावशोणितम् समत्तस्थयोधास्तद्रूपास्तत्पराक्रमाः यावन्तः परिजास्तस्य शरीरात् रक्तबिन्दवः तावन्तः पुरुषाजातास्तद्वीर्यबलविक्रमाः तेषाभिगुतस्तस्तपुरुषा रक्तसम्भवाः समं मातृभिरत्योग्रशस्त्रपातादिभीषणम् पुनश्च वज्रपातेन क्षतमस्य शिरो यदा वाहरक्तं पुरुषास्ततो जाताः सहस्रशः वैष्णवी समरे चैनं चक्रेणाभिजघानः जगया ताडयामास ऐन्द्रियमसुरेश्वरम् वैष्णवी चक्रभिन्नस्य रुधिरस्रावसम्भवैः सहस्रशो जगद्व्याप्तं तत्प्रमाणैर्महासुरैः शक्त्या जघानकौमारी वाराही च दासिना माहेश्वरी त्रिशूलेन भिन्नबीजं महासुरम् सचापितजातीत्यः सर्वा एवाहनत्पृथके माते कोपसमाविष्टो
रक्तबीजो महासुरः तस्याह तस्य बहुधा शक्तिशूलादिभिर्भुवि पपादयो वैरक्तो हस्तेनासंशदसोऽसुराः तैश्चासुरासम्भूतैरसुरैः सकलं जगत् व्याप्तमासीत् ततो देवा भयमाजग्मुरुत्तमम् तान् विषण्णान् सुरान् दृष्ट्वा चण्डिका प्राह सत्वरम् उवाच कालीं चामुण्डे विस्तीर्णं वदनं कुरु